ॐ सर्वस्य लोभं धरिष्यामि दशाङ्गं गुप्तनो लोभं सुगन्धं च मनोहरम् कपिलो विनादाराज्ञैव पर्यन्तं वन्दे धूपोऽयं धूपमाख्यापयामि। धूपोये दीपं दर्शयामि, एकदीपं दर्शयामि, आनन्ददीपं दर्शयामि, महाज्योतिं दर्शयामि। ज्योत्योपवित्राणां श्रीमहाप्रसादनैवेद्यं निवेदयामि। कदलेवलसमयुग्धनाभवल्लिताम्बूलसर्वाभविष्टे महाप्रसादनैवेद्यं निवेदयामि। नैवेदाक्षमन्यं समर्पयामि। आनन्दनीराञ्जने कर्पूरनीराञ्जनं समर्पयामि। ॐ वन्दे वनभद्रकाली पातारविन्दे इति परिपूरणचरणा।